अथ कैवल्यपादः जन्मौषधिमन्त्रतपः समाधिजाः सिद्धयः जात्यान्तरपरिणामाः प्रकृत्या पूरात् निमित्तमम् अप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यस्मिता मात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तम् एकम् अनेकेषां तत्र ध्यानजम् अनाशयम् कर्मा शुक्ला कृष्णं योगिनस्त्रिविधमितरेषाम् ततस्तद्विपाकानुगुणानाम् एवाभिव्यक्तिर्वासनानाम् जातिदेशकालव्यवहितानाम् अपि आनन्तर्यां स्मृतिसंस्कारयोरेकरूपत्वात् तासाम् अनादित्वं चाशिषो नित्यत्वात् हेतुफलाशयालम्बने हि सङ्गृहीतत्वात् तेषाम् अभावे तदभावः अतीतानागतं स्वरूपतोऽस्ति अद्वभेदात् धर्माणाम् ते व्यक्तसूक्ष्माः गुणात्मानः परिणामैकत्वात् वस्तुतत्त्वम् वस्तुसाम्ये चित्तभेदात् तयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रं वस्तु तत् अप्रमाणकं तदा किं स्यात् तदुपरागपेक्षित्वात् चित्तस्य वस्तु ज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गः स्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमायास्तद् आकारपुत्तौ स्वबुद्धिसंवेदनम् द्रष्टदृश्योपराक्तं चित्तं सर्वार्थम् तदसङ्ख्येयवासनाभिश्चित्रम् अपि परार्थं संहत्यकारित्वात् विशेषदर्शिन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तच्चिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानम् येषां क्लेशवदुक्तम् प्रसङ्ख्याने अपि अकुसीदस्य सर्वथा विवेकख्यातेः धर्ममेघसमाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्य ज्ञाताच् ज्ञेयमल्पम् ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां क्षणप्रतियोगिपरिणामपरान्तनिर्ग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठावाच्चितिशक्तिरिति इति कैवल्यपादः।